श्रीविघ्नविनाशकस्तोत्रम् ईशानो डुण्डिराजो गणपतिरखिलाघौगनाशो वरण्यो देवानामग्रगण्यः सकलगुणनिधीर्योग्रपूजाधिकारी विद्याधीशो बलिष्ठः षडरीविदनलः सिद्धिबुद्धिप्रदाता जीवानं मुक्तिहेतुर्जयति भवहरः श्रीगुरुः सौख्यसिन्धुः विघ्नान्हन्तीति योऽसौ श्रुतिषु निगदितो विघ्नहेति प्रसिद्धो व्यक्ते वा व्यक्तरूपे प्रणवमपरयं ब्रह्मरूपः समात्रः यो व्यक्तो भक्तहेतुर्निरवधिरमलौ निर्गुणो निष्क्रियोऽपि भक्तानां भुक्तिहेतौ विदलयति कृतं वायिकस्याद्वयः सः सर्पो रज्जुर्हि यद्वन्न भुजग इति सा कथ्यते रज्जुसर्पे विश्वं ब्रह्मैव तद्वन्न च जगदिति तथकिर्विदं ब्रह्मवाक्ये सत्तासामान्यसर्पात्कथितमपिश्च यो दृश्यरूपो न तादृग्दृश्यं यद्विघ्नकृत्सात्तदपनतीयो बोधतो विघ्नहायं सर्वं ब्रह्मस्वरूपं परमपरयुतं विश्वमाभाति यच्च चैतन्यस्याद्वयत्वात् गदित इति च यो दृश्यरूपोऽप्यरूपः मायातत्स्वर्गकार्यं जडमिति कथितं यं विनाभावमेति सर्वत्रावस्ति तदनुभव इति स्वादनाद्वद्वयः स भात्यस्तानन्दरूपो सदसुखजलतारूपदृश्येस्ति यो वै नित्यो नित्याधिकाराम् भवति किल तथा चेतनस्य चेतनानां सर्वश्चैतश्च मायाकृतसुखमिव यत्प्रार्थते तद्गणेशो यस्तं सर्वादिभूतं भजत जगति भो सारभूतं वरेण्यं नित्यं यन्निर्विकारं निरतिशयसुखं ब्रह्म तन्मत्स्वरूपं ज्ञात्वा विश्वातिभूतः सकलविदलयन् पार्चिशाश्वस्त आसे माया तत्कार्यमेतत् स्पृशति न मयि वा दृश्यते नाभिराशीन् मययाः सर्वशक्तेः पर इति सततं यः स एवाद्वयोऽहं ब्रह्मानन्दकरो यमात्मपतितः श्रीडुण्ढीराजस्तवः विघ्नाघौघनप्रचण्डपवनः पञ्चाननः मायाव्यालकुलप्रमत्तगरुडो मोहाटविहव्यवाड आनाङ्ग्यनिवारणैकतरणिभेदाब्धिकुम्भोद्भवः